नमस्सर्वेभ्यः लघुसिद्धान्तकौमुद्याः अभ्यासचर्चावर्गे सर्वेषां स्वागतम्। एनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम्। पाणिनीय प्रवेशाय लघु सिद्धांत कौमुदी अद्यतन प्रथम अभ्यास सन्ति सूत्र संधेः ये वक्तुम् इच्छन्ति हस्तमुनयः। उमा भगिनी उमा भगिनी श्रूयते वा? आं श्रूयते भगिनि। शुभसायं। दयमानस् तिक्तिभः स्टानुष्टुः स्टानु स्टनाष्टुः स्टुनाष्टुः इत्यनेन स्तोः स्टुना योगेष्टुः स्यात् सूत्रार्थः। टकारे परे सकारस्य स्थाने शकारः आदेशः। दयमानस् टिक्तिबः दयमानश् टिक्तिबः इति भवति। सूत्रमस्ति स्टुनाष्टुः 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 इति सूत्रेण सकारस्य सकारेण योगे शकारादेशः भवति, मूर्धन्यशकारः। दयमानश् टिक्तिबः दयमानश् टिक्तिबः। अग्रिमपि वदतु। अस्तु भगिनि। नदत् नदत् डक्का जलां जशोन्ते इत्यनेन जस्त्वं भवति। नदत् डक्का स्टुनाष्टुः इत्यनेन श्रुत्वं भवति। नदत् डक्का समीचीनं। जलां जशोन्ते इत्यनेन दकारस्य जष्टुं दकारः, स्टुनाष्टुः इत्यनेन दकारस्य डकारः, नदत् नदत् डक्का इति भवति। धन्यवादः। धन्यवादः। अखिला सुरेश भगिनी नमस्ते भगिनि। नमस्ते। पिशश् योगः तम् अत्र स्तोः स्टुनाष्टुः इत्यनेन सूत्रेण शकारस्य स्थाने तकारस्य स्थाने टकारः आदेशः भवति, तस्मात् पिष्टम् इति अन्तिमपदं निष्पन्नं भवति। सूत्रं स्टुनाष्टुः इत्येव, स्तोः इस् आल्सो देर् बट् द सूत्र इस्टुनाष्टुः इति सूत्रेण तकारस्य शकारेण योगे तकारः भवति, पिष्टम् अग्रिमपदमपि वदामि वा? वदतु। अस्तु। कुर्वन् योगः षष्ठः अत्र तोः षि इति एतत् स्टुनाष्टुः निषेधस्तु सूत्रमस्ति, तस्मात् कारणात् अत्र नकारस्य स्थाने किमपि आदेशः न भवति, कुर्वन् षष्ठः इत्येव अन्तिमपदं भवति। समीचीनं। निषेधः अस्ति यतोहि नकारः तवर्गः अस्ति, षकारे परे स्तुत्वं न भवति, कुर्वन् षष्ठः इत्येव भवति। धन्यवादः भगिनि। धन्यवादः। दीपा रङ्गराजन् राम राम। नमस्ते। नमस्ते। युधिष्ठिरः तत्र पदान्ते नास्ति, अतः स्टुनाष्टुः इत्यनेन अपि शकारः एव भवति। स्टुनाष्टुः इत्यनेन किं भवति? स्टुनाष्टुः इत्यनेन स्तोः सकारतवर्गयोः
शकारे टवर्गाभ्याम योगे शकारः भवति युधि स्थिरः इति अस्ति अतः सकारस्य स्थाने शकारः भवति तवर्ग तवर्गस्य किं भवति द करस्पोंड द तवर्ग विल बी रिप्लेस बाय द करस्पोंडिंग तवर्ग ओके हियर वी हैव सेकंड द्वितीय थकारः अस्ति तो तस्य स्थाने तवर्गे द्वितीयः वर्णः कः अस्ति तो सुनास्तु इत्यनेन युधिष्ठिरस्य शकारेण योगे थकारः भवति बेसिकली द टवर्ग द करस्पोंडिंग टवर्ग सो ठ भवति युधिष्ठिरः अग्रिममपि वदामि वा षष् प्लस् सरितः अत्र झलां जशौन्ते इत्यनेन षड् सरितः इति भवति तदनन्तरं खरिच इत्यनेन षट् सरितः टकारः भवति डकारस्य स्थाने समीचीनं झलां जशौन्ते इत्यनेन षकारस्य जष्टुं डकारः षड् प्लस् सरितः खरिच इत्यनेन षट् प्लस् सरितः षट् सरितः इति भवति समीचीनं धन्यवादः गणपतिमहोदय नमस्ते भगिनि नमस्ते गुरुमान् ढयते गुरुमान् गरुत्मान् डायते तत्र अत्र शुनाष्टुः इत्यनेन नकारस्य नकारः आदेशः भवति तस्मात् गरुत्मान् डायते इति सुनास्तु इत्यनेन नकारस्य नकारः भवति सो द नकार इस् तवर्ग सुनायोगे स्तुः भवति सो द नकार इस् रिप्लेस् बै द करस्पोण्डिङ्ग् लेटर् आफ् तवर्ग नकारः न सो गरुत्मान् डयते अत्र गरुत्मान् इत्युक्ते अर्थः कः गरुत्मान् किम् इति गरुडः डयते इस् टु फ्लै डयते इस् फ्लै अस्तु अग्रिममपि वदामि खलु षष् नगर्यः तत्र षड् इति प्रथमं जष्ट्वात् षड् भवति प्रथमं जष्ट्वात् तदनन्तरं ष्टुत्वमेव भवति खलु तत्र निषेधं न भवति तस्मात् षण्णगर्यः इति तत्र सूत्रं पदान्ताट्टोर्णां तदनन्तरम् अत्र वार्तिकम् अस्ति खलु नगरीणाम् इति वाच्यं तस्मात् षण्णगर्यः इति अन्तिमरूपं भवति प्रथमं जलां दशोन्ते इत्यनेन जष्ट्वं भवति षड् प्लस् नगर्यः अनन्तरम् अत्र यद्यपि पदार्थतोरणाम् इति निषेधप्राप्तिः परन्तु अनां नवति नगरीणाम् इत्यनेन निषेधस्य पुनः निषेधः अस्ति सो इट् बिकम्स् नकार स्तुत्वं हेपन्स् अनन्तरं यरोनासिकेन अनुनासिको वा इत्यनेन डकारस्य नकारः भवति नकारः भवति षण्णगर्यः अपि अस्ति तत्र
षण्णगर्यः इति अन्तिमरूपम् षण्णगर्यः तो प्रथमं जष्टुम् अनन्तरं द्वितीय नकारस्य ष्टुत्वं भवति आम् ओवर्रूलिङ्ग् द निषेध वै दस्वात् वार्तिक अनां नवति नगरीणाम् इति वार्तिकेन इट् ओवर्रूल्स् द ष्टुत्वनिषेध अण्ड् द ष्टुत्व हेपन्स् फार् नगर्यः नकार बिकम्स् नकार अण्ड् द षड् नकार आफ् षड् दट् बिकम्स् नकार बै अरोनासिके इत्यनेन इट् इस् फालोड् बै अनुनासिक नकार इस् द अनुनासिक लेटर् सो द यर् पदान्त यर् इस् नकार दट् बिकम् अनुना इट् इस् करेस्पाण्डिङ्ग् अनुनासिक विच् षण् प्लस् षण् नगर्यः षण्णगर्यः धन्यवादः अग्रिमं वदति वा आम् दृष्टः तत्र तदपि पदं नास्ति धातुः दृश्यति तेन श्रुत्वमेव भवति दृष्टः तकारस्य टकारादेशः भवति तस्मात् दृष्टः इति अन्तिमं रूपम् दृश् प्लस् तः इट् इस् प्रकृति अण् प्रत्ययः धातु अण् प्रत्ययः द्रष्टुं न भवति स्तुनाष्टुः इत्यनेन तकारस्य तकारः भवति दृष्टः इत्येव दृष्टः डैरेक्ट्लि डैरेक्ट्लि स्तुत्वं भवति आम् धन्यवादः कामाक्षी भगिनी नमस्ते भगिनि इट् तत्र जलां जश्वन्ति इत्यनेन ईड् तत्र इति भवति तदनन्तरं नपदान्तात् तोरणम् अतः अष्टुत्वं न भवति इट् तत्र चत्वं हरी च इत्यनेन इट् तत्र इति चत्वं भवति समीचीनं जलां जशोन्ते इत्यनेन जष्टुं भवति इड् प्लस् तत्र अत्र प्राप्तिः अस्ति सूत्रस्य प्राप्तिः अस्ति परन्तु न पदान्ततोरणाम् इत्यनेन निषेधः सो श्रुत्वं न भवति हरिच सो नेक्स्ट् स्टेप् इस् हरिच इत्यनेन चर्त्वं भवति डकार इस् रिप्लेस् बै द खर् लेटर् छर् सो टकार इट् तत्र इट् तत्र इति भवति धन्यवादः नेक्स्ट् वेदास् षष् अङ्गानि षष् अत्र षड् अङ्गानि इति जलां जशोन्ते इति इत्यनेन भवति सो षड् अङ्गानि वेदास् षडङ्गानि तत्र शुना स्टुः इत्यनेन सकारस्य शकारादेशः सो वेदास् षडङ्गानि समीचीनं केन् यु टेल् वै वि डू लैक् दट् वै डू वि डू वै आर् यु गोयिङ्ग् षष् ऐ मीन् इट् इस् करेक्ट् इस् करेक्ट् But why we are doing Shash plus Angani first and then Vedas plus Shash? Can you tell? Na jana mi bagini. It was easy for me, so I did it that way. No, it is intuitively correctly, but yes. Can you guess the reason? Maybe Shadangani, Vedas, Shadangani. The clue is Sutra number. Oh. So we have to first do problem because shash plus angani what we are doing it is jashtva right jalam jashvante is 239 okay in tripadi the sutra krama asiddham asti so first so okay. We follow the sutra angani So this the whole thing is one
संधि हैपनिंग साइमल्टेनियस हैपनिंग टुगेदर षष्ठ प्लस अंगानि इज जस्त्वम सो बाय द इन द त्रिपादी बाय ऑर्डर फर्स्ट वी डू द जस्त्वम षष्ठ प्लस अंगानि दैट बिकम्स शकारस्य जस्त्वम नकारः भवति षड् प्लस अंगानि स्तुनाष्टुः इज 8-4 ओके सो फर्स्ट वी डू द जस्त्वम एंड देन स्तुत्वम वेदास प्लस षडंगानि सकारस्य शकारादेशः आदेशः वेदास षडंगानि महालक्ष्मी भगिनी अक्षिणस् योगः शाकाग्रात् योगः दयन्ते शाकाग्रात् दयन्ते जलां जशोन्ते इति तकारस्य स्थाने दकारः आदेशः भवति अनन्तरं श्रुणाष्टुः इति सूत्रेण दकारस्य दकार आदेशः भवति शाकाग्रात् दयन्ते पक्षिणस् शाकाग्रात् दयन्ते स्तोः श्रुणाष्टुः श्रुणाष्टुः इति सूत्रेण सकारस्य शकारादेशः भवति पक्षिणः शाकाग्रात् दयन्ते इति ऑर्डर् जस्ट् नौ इन् त्रिपाद्यां वयं क्रमेण एव आगच्छामः फस्ट् जस्त्वं स्तोश्चुनाष्टुः इस् 8-4-40 स्तुनाष्टुः कम्स् आफ्टर् दट् सो फस्ट् वि डू द श्रुत्वम् अण्ड् देन् श्रुत्वम् ओके सो फस्ट् शाकाग्राद् दयन्ते शाकाग्राद् दकारस्य जस्त्वं शाकाग्राद् दयन्ते देन् वि डू द श्रुत्वं पक्षिणः प्लस् शाकाग्रात् अत्र श्रुत्वं कुर्मः सोष्णाश्रुः इत्यनेन श्रुत्वं सकारस्य शकारादेशः देन् विरोध श्रुत्वं श्रुणाश्रुः इत्यनेन दकारस्य डकारः सो पक्षिणः आन्सर् पक्षिणः शाकाग्रात् दयन्ते जष्ट्वं श्रुत्वं अण्ड् देन् श्रुत्वं अग्रिमम् अपि वदति वा पदान्तात् टोः पदान्तात् टोः श्रुणाष्टुः इति सूत्रेण टकारस्य स्थाने टकारः नो पदान्तात् प्लस् टोः सो एस् भगिनी हस् सेड् वि स्टार्ट् फ्रम् जष्ट्वा अण्ड् कम् लैक् दट् वन् पदान्तात् प्लस् टोः दट् इस् स्प्लिट् स्प्लिट् वि गेट् इट् इन् द अट् द बिगिनिङ्ग् इट् सेल्फ् आफ्टर् दट् जस्ट् त्वं वि डू इन् दट् आर्डर् आर्डर् आफ् त्रिपादी विच् एवर् इस् अप्लिकबल् पदान्त जलां जशोन्ते इति सूत्रेण तकारस्य दकारादेशः भवति पदान्तात् टोः श्रुणाष्टुः इति सूत्रेण पदान्तात् पदान्ताड् टोः करीच इति सूत्रेण पदान्तात् टोः पदान्तात् पदान्तात् तोः दट् इस् द एक्चुलि दट् इस् ओन्ली द स्प्लिट् फार्म् दट् इस् द एक्स्पेक्टेड् आन्सर् सो वि टेक् दट् फस्ट् अण्ड् देन् डू इट् जलां जशोन्ते जश् इत्यनेन जष्टुं पदान्ताद् तोः सुनास्तुः इत्यनेन पदान्ताड् दकारस्य स्तुत्वं डकारः देन् खरीस इत्यनेन पदान्तात् प्लस् तोः धन्यवादः
मैथिली भगिनी नमस्ते भगिनी तोषी तोस योगः शी शुनाष्टुः इति सूत्रेण तोष शी भवति तोस लशी शुनाष्टुः इत्यनेन सकारस्य सकारादेशः तोष शी अग्रिम वदामि वा बृहद् बृहद् डमरुः बृहत् जलां जशोन्ति इति सूत्रेण बृहद् भवति तदनन्तरं बृहद् योग डमरुः स्टुनाष्टुः इति सूत्रेण बृहद् डमरुः भवति बृहत् प्लस् डमरुः जलां जशोन्ति जश्त्वं बृहद् स्टुनाष्टुः इत्यनेन डकारः बृहद् डमरुः धन्यवादः आर रामनाथन महोदय नमस्ते शरत चंद्रक शरत शरत प्लस चंद्रक जलां जशोन्ति सूत्रेण शरद बिकम शरद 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 चंद्रक शरद बिकम शरद स्तोस्तनाशुः सूत्रेण शरद बिकम शरज शरज चंद्रक देन आफ्टर वर्ड करीच सूत्रेण जकार से स्थाने चकार आदेशक भवति शर शरद चंद्रक इति फाइनल फाइनल फॉर्म शरद सो स्टार्टिंग प्रारंभ रूप शरद होंगे शरद प्लस चंद्र जलाम जशोन्ति सो विदु जश्त्व शरद होंगे सो सोष्टुनाष्टुः इत्यनेन शरज जकार दकारस्य जकारः भवति शरज प्लस चंद्र खरीच इत्यनेन चर्त्वं शरज चंद्र इष्टम इष् प्लस टम टुनाशो सूत्रेण शकार से स्थाने शकार का आदेश सो इष् प्लस टम इष् प्लस टम एक्चुअली द स्टार्टिंग इज सकार इष् प्लस सकार देन द टुनाशो इतने सकार बिकम सकार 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 धन्यवाद धन्यवाद सुब्रह्मण्यम महोदय सुब्रह्मण्यम जस्ट अनम्यूट योरसेल्फ सुब्रह्मण्यम गोपालन महोदय श्रूयते वा यस हरि ओम श्रूयते महोदय आई कैन हियर या या अस्त पश्यन् पश्यन् डमरुकम् पश्यन् पश्यन् धक्काम् धक्काम् पश्यन् प्लस धक्काम् देन स्तोष्टुनाष्टुः नकारस्थाने नकारः भवति पश्यन् डक्का स्तुनाष्टुः एव स्तुनाष्टुः स्तोः द ओन्ली फॉर स्तोष्टुनाष्टुः फॉर दिस इट इज ओन्ली स्तुनाष्टुः पश्यन् प्लस धक्का स्तुनाष्टुः इत्यनेन नकारस्य नकारः भवति ढकारस्य ढकारस्य योगे नकारः भवति पश्यन्तु अत्र स्थो किमर्थम् अहं योजितवान् इत्युक्ते पश्यन् अस्ति तत्र तकारः तकारान्त अस्ति तदर्थं यदि वयं पूर्णं न वदामः देन् स्तुनास्तुः तत्र योजितुं न शक्नुमः खलु यदि वयं स्तुनास्तुः वदामि
the sutra is only stunashtuhu. अस्तु परंतु तत्र नकारः अस्ति नकारस्य नकारः कदा कथं भवति इति फॉर अंडरस्टैंडिंग या या तदर्थमेव तवर्गस्तादिः तवर्गस् प्लस ट प्लस आदिः तवर्ग स्थादिः स्तोष्टुनस्तु अत्र पुनः तदेव उमादेवी भगिनी नमस्ते भगिनी नमस्ते सुहृद् जगामा सुहृद् जगामा इति जलाम जशवन्ते इत्यनेन जगामा देन सुहृद् जगामा इति स्तोः चुनाश्चुः त्वं भवति सुहृद् प्लस् जगामा जलाम दशोन्ते सुहृदेव तोश्चुनाश्चुः इत्यनेन जलाम दशोन्ते इत्यनेन सुहृद् दौकते देन दकारः जकारः भवति सुकृज् दौकते इति इष्टुत्वा No, no, there is, here it is only dhakara, right? There is okay. no either for shutva. Shutva happens. Suhrud daukate. Dakaraha becomes dakaraha. Yes, correct. Suhrud dhalam dashonte, suhrud daukate. So, ityanena, ityanena suhrud daukate. Sunastu ityanena. दकारस्य डकारः सुकृत् धौकते धन्यवादः थैंक यू भगिनी विजयलक्ष्मी भगिनी अनम्यूट योरसेल्फ एंड यू कैन से नमस्ते भगिनि चलच्चित्रं चलच्चित्रं स्तोः चुनाश्चुः चलत् प्लस् चित्रं सो वी डू व्हाट आर द सीरीज ऑफ थिंग्स वी डू चलत् चित्रम् अग्रे तु खरीवर्णः अस्ति इति तावदेव पर्याप्तं खलु वी डू जष्ट्वं नो जष्ट्वं बै डिफॉल्ट वी हैव टू डू एवं वा अस्तु चलत् जष्ट्वं कृत्वा झलां जशोन्ते इत्यनेन चलत् चित्रं खरी च इत्यनेन After that, at least chutvam happens. Anantaram stoho chunashchuhu ityanena chalaj chitram. Anantaram kharicha ityanena chalaj chitram. So, yes. So even though we might think that, okay, directly we can do stoho chunashchuhu or kharicha, but in some cases it makes a difference. So we do jashtvam. Chutvam and then chatvam. So chalat plus chitram, jalam jashonte ityanena jashtvam. So chalad plus chitram, then soshtinashtuhu ityanena chutvam, chalaj plus chitram, kharicha ityanena chatvam, chalat chitram.
कन्या षोडश अत्र कन्यास दन्त्यस आगच्छति कन्यास षोडश ष्टुनाष्टुः इति सूत्रेण तावदेव खलु समीचीनं कन्यास षोडश ष्टुनाष्टुः इत्यनेन कन्या षोडश तावद् धन्यवादः अन्तिम एकम् अपि करोमि वा अत्र षण्णवति षष्णवतिः इति प्रथम स्तरे षष्णवतिः षष्णवति इत्यस्य झलां जशौन्ते इत्यनेन षड् नवति इति भवति षड् नवति अनन्तरं न पदान्तात् टोरनां तत्र वार्तिकम् अपि अस्ति अनां नवति नगर्यः इति वार्तिकेन षण्णवतिः इति षड् प्लस् नव नकार बिकम्स् नकार actually it thing it becomes by the vidhi sutra there is shtunashtu only okay the understanding sutra nisheda ha nanavati nagarinam iti vartikena the nisheda gets overruled that is the understanding there but the vidhi sutra is shtunashtu only ha anantaram yaro anunasike anunasiko va ityanena shannavati iti bhavati शश प्लस नवति सो वी स्टार्ट विद द प्रारंभ रूपम शश शश प्लस नवति जश्व जलाम जशोन्ते इत्यनेन जश षड् प्लस नवति देन सुनाष्टुः इत्यनेन द नवति द नकार गेट्स नकारस्य स्तुत्वं भवति न षड् प्लस नवति इति भवति द अनाम नवति नगरीणाम् इट इज This is the vachya which vartika which overrules the nisheda. Okay, that is just for we can mention it for reference for understanding. Shad plus navatihi, the shad the dakara of shad that becomes nakara by yaronunasike anunasikova. Ityanena dakarasya anunasika bhavati. So shan plus navati. भगिनी सन्देह अस्ति गरुत्मान इति पदे मतु प्रत्यय खलु तत्र तर्हि प्रत्यये भाषायां नित्यम् इति वार्तिकस्य प्रसक्तिर्नास्ति वा दट् इस् अ डिफरेंट कॉन्टेक्स्ट Here it is garutman plus dayate, right? The it's only with the nakara. Garutman iti pade eva. Garutman iti pade garut yogaha matu. Prayaha takaraha ante bhavati chet makarasya vakaraha bhavati iti bhagini uktavati. Parantu atratu man iti eva asti. Tarhi matu pratyayasya प्रसक्ति अत्र किमर्थं नास्ति प्रत्यये भाषायां नित्यम् इति गरुन्मान् इति ऐ एम् नाट् श्योर् पासिबिलिटीस् देर् इट् इस् देर् बट् ऐ एम् नाट् श्योर् वै इट् इस् डसन्ट् हापन् ऐ एम् नाट् श्योर् अबौट् इट् लास्ट् ऐ एम् नाट् श्योर् अहं गणे पृष्टवती आसम् भगिनी दृष्ट्वा यदि अस्तु धन्यवादः भगिनि नेक्स्ट् दिशा देखते तु अनुनासिकसन्धि अखिला भगिनि एकं निमिषं भगिनि क्षम्यताम् एकं निमिषं विपद् योगः मय अत्र मय इति तद्धितप्रत्ययः अस्ति
विपद यरोनुनासिके नुनासिके वा इति यद्यपि सूत्रस्य प्रसक्तिः अस्ति तथापि अत्र प्रत्यये भाषायां नित्यं वा नित्यम् इति क्षम्यतां नित्यम् इति वार्तिकम् अस्ति तदनुसृत्य अत्र मय इति तद्धितप्रत्ययः विपन् मय तस्मात् अन्तिम पदं विपन्मय इति निष्पन्नं भवति अनन्तरं प्रत्यये भाषायां नित्यं सो दिस् मय इस् मय प्रत्यय सो प्रत्यये परे नित्यम् अनुनासिकः भवति सो विपन् मय देर् इस् नो इट्स् नाट् आप्शनल् नित्यं विपन्मय विपन् विपन्मय एव मयः विसर्गमस्ति विपन्मय नेक्स्ट् कतिचित् दिनानि अत्र जलां जशोन्ते इत्यनेन तकारस्य स्थाने दकारः भवति कतिचिद् दिनानि इति भवति तदनन्तरं कतिचिद् दिनानि इत्येव तत्र अनन्तरं किमपि न सम्भवति जलां जशोन्ते इत्यनेन जष्टुं कतिचिद् दिनानि भगिनी मम एकः प्रश्नः अस्ति पूर्वत्र ष्टुनाष्टुः तः एकत्र मम प्रश्न अन्ते पृच्छामि भगिनि ओके उमा भगिनी श्रूयते वा भगिनी आं श्रूयते रुक् प्लस् मन्त्रः जलां जशोन्ते इत्यनेन जष्टं भवति रुक् मन्त्रः यलोनुनासिके अनुनासिको वा इति सूत्रेण अनुनासिकः गकारस्य स्थाने अनुनासिकवर्णः ग ऋङ् मन्त्रः इति भवति विकल्पेन ऋग् मन्त्रः अपि भवति ऋङ् मन्त्रं भवति ऋग् प्लस् मन्त्रः अनन्तरं रोनुनासिके नुनासिको वा इत्यनेन विकल्पेन अनुनासिक पदान्ते यरः गकारस्य विकल्पेन अनुनासिकः ऋङ् मन्त्रः इति भवति पक्षे अपरस्मिन् पक्षे यदि अनुनासिकः नास्ति चेत् ऋग् मन्त्रः ओके सो वी हाव् टु फार्म् ऋङ् मन्त्रः और् ऋग् मन्त्रः दीपा भगिनी राम राम मृद् नीतिः इति अस्ति मद् तत्र जलां भगिनि मद् प्लस् नीति मद् श्रूयते वा आं श्रूयते मद् नीतिः इति अस्ति जलां जशोन्ते इत्यनेन दकारः एव मद् नीतिः यरोनुनासिके अनुनासिको वा इत्यनेन मन् नीतिः इत्यपि भवितुमर्हति विकल्पेन विकल्पेन सुजष्ट्वं मद् प्लस् नीतिः यरोनुनासिकेनुनासिको वा इत्यनेन दकारस्य अनुनासिकवर्णः नकारः भवति विकल्पेन सो मन् नीतिः और् मद् नीतिः मन् नीतिः मद् नीतिः रूपद्वयं निकन्ते महान् लाभः तत्र तोर्लि इत्यनेन अनुनासिकलकारः आदेशः भवति महान् लाभः इति भवति नित्यं विकल्पः नास्ति तत्र तोर्लि इत्यनेन तकारस्य नकारस्य परसवर्णः अनुनासिकलकारः भवति महान् लाभः तावदेव महान् लाभः इति भवति धन्यवादः गणपतिमहोदय धिक् मूर्खं तत्र ककारस्य पञ्चमः वर्णः ङकारः प्रथमं जस्त्वं क्षम्यताम् आम् प्रथमं जस्त्वम् आदौ करणीयं
अस्मात् दिग् इति भवति दिग् मूर्खं तदनन्तरं अरोनुनासिका अनुनासिके वा इत्यनेन दिङ् मूर्खम् इति भवति अनन्तरं विकल्पेन दिग् मूर्खम् अपि भवितुमर्हति खलु विकल्पेन अनुनासिका भवति सो इट् अनुनासिका हेपन्स् देन् दिङ् मूर्खम् अदर् फार्म् इस् दिग् अनुनासिक अस्तु अनुनासिक अभावे अभावेन अस्तु और वी कैन सी पक्षे द अदर ऑप्शन इज सो जलाम दशोन्ते दिग् दिग् प्लस मूर्खम अनुनासिकः भवति विकल्पेन दिग् मूर्खम सो अभा द पक्षे दिग् मूर्खम दिग् मूर्खम दिग् मूर्खम और दिग् मूर्खम अस्तु आम् आम् अग्रिममपि वदामि जगत् लीयते अत्र आदौ जष्ट्वात् जगद् लीयते भवति तदनन्तरं तोर्ली इत्यनेन जगल् लीयते इति भवति तकारस्य लकार आदेशः भवति झगल् लीयते इति भवति जलां दशवन्ते जष्ट्वं जगद् प्लस् लीयते तोर्ली इत्यनेन दकारस्य लकारः झगल् लीयते तदनन्तरं जगद् लीयते अपि भवितुं विकल्पेन वा तत् भवति नित्यं भवति अस्तु अस्तु धन्यवादः कामाक्षी भगिनी अप् मात्रा जष्ट्वं जलां जशोन्ते इत्यनेन पकारस्य बकारः अब् मात्रा इति भवति अनन्तरं प्रत्यये भाषायां नित्यम् इति वार्तिकेन नित्यम् अनुनासिकम् अम् मात्रा इति समीचीनं समीचीनं जलां दशोन्ते तेने दष्टुम् अब् प्लस् मात्रं मात्रा प्रत्यये भाषायां नित्यम् इत्यनेन दिस् इस् मात्र दिस् मात्रच् प्रत्यय सो नित्यम् अनुनासिकः भवति अम् मात्र तत् ण्यकारः यरोन् जष्ट्वमेव तद् ण्यकारः तदनन्तरं यरोनुनासिक अनुनासिको वा इत्यनेन विकल्पेन तन् ण्यकारः भवति अथवा तत् ण्यकारः आल्सो हेपन् आफ्टर् जष्ट्व श्रुत्व हेपन् बिकास् तोः दकारः अस्ति फालोड् बै अस्ति चवर्ग चवर्ग सो फस्ट् जष्ट्वम् आफ्टर् दट् श्रुत्वं सो वाट् हेपन्स् बै थ्रू चकारः सो तकारः तदनन्तरं सो फस्ट् फार्म् तन् फस्ट् फार्म् तञ्ज्ञकारः सो विकल्पेन यरोनुनासिक इति विकल्पेन तञ्ज्ञकारः समीचीनं सो फस्ट् जलां दशवन्ते इत्यनेन दकारः भवति एण्ड् द निमित्त फस्ट् चुत्व इस् देर् तोष्टुनाष्टुः इत्यनेन दकारस्य सिन्स् इट् इस् फालोड् बै द ण्यकार चवर्ग चुना इस् दे सो द दकार बिकम् जकार श्रुत्वं भवति अनन्तरं यरोनुनासिकेनुनासिको वा इत्यनेन अनुनासिकः सो जकारस्य पदान्तयरः जकारस्य करेस्पाण्डिङ्ग् अनुनासिकः ण्यकारः भवति विकल्पेन सो तङ् ण्यकारः और् द अदर् आप्शन् विकल्प द अदर् आप्शन् इस् तङ् ण्यकारः दट् हौ द हौ डस् दट् कम् मीन्स्
तज प्लस न्यकार तो जकार न्यकार यूनिट कंबाइन इट बिकम न्यकार राइट सो तं न्यकार महालक्ष्मी भगिनी इंधनम जष्ट्वम अब इंधनम तदनंतरम विल सॉरी जष्ट्वम न भवति अविंधनम एव संधि न भवति जष्ट्वम भवति जलां दशोन्ते इत्यनेन जष्ट्वम् अब् प्लस् इन्धनं सो अभिन्धनं तावत् धन्यवादः सूत्रं सन्धिं विभजत महालक्ष्मी भगिनी इन्न इन्न चेत् न जलां दशोन्ते इति सूत्रेण तकारस्य स्थाने दकारः भवति चेद् न करोनासिके नास्को वा इति सूत्रेण चेन्न इति भवति समीचीनं जलां जष्ट्वं जलां दशोन्ते इत्यनेन जष्ट्वं देन् यरोनासिके नुनासिको वा इत्यनेन दकारस्य अनुनासिकः विसस् नकार सो चेन् प्लस् न नेक्स्ट् अग्रिमम् दिङ् मां दिक् मां प्रथमं दिक् मां जलां दशोन्ते इति सूत्रेण दिग् माम् इति भवति यर्मनुनासिके वा इति सूत्रेण दिङ् माम् इति भवति समीचीनं दिक् प्लस् मां दट् इस् द फैनल् अस्ति फैनल् इस् द फार्म् जष्ट्वं भवति दिग् दिग् प्लस् मां जलां दशोन्ते इत्यनेन देन् यरोनासिके अनुनासिको वा दिङ् प्लस् मां सन्देहः अस्ति प्रत्यये भाषायां नित्यम् इति मयत् मात्र इति प्रत्यये भवति तद्धितप्रत्ययः वा मातु प्रत्यये न भवति किल वाट् इस् द क्वेश्चन् मतु प्रत्यये न भवति इति पृच्छति वा प्रत्यये भाषायां नित्यं तदितप्रत्यये मयत् च मात्र किल मतु न भवति यूश्वलि वि हेव् कम् अक्रास् एक्साम्पल्स् आफ् मयत् अण्ड् मात्र मतु आल्सो थिङ्ग् शुड् हेपन् बट् ऐ एम् नाट् श्योर् वेदर् देर् आर् सम् एक्सेप्शन्स् आर् देर् but the sutra says it is only pratyaye when followed by any pratyaya which is an anunasika letter then the anunasika nityam bhavati itieva generally it is given as pratyaya that's all there is no distinction like that so it should happen for matup also but I am not sure about it we'll confirm with Bhagini not sure whether it will happen for matup whether it applies for matup or not I'm not sure about it I will find out from him dhanyawad next one you can say bhagini mahalakshmi ji ha vidyut leka pratamam vidyut leka जष्ट्वं भवति अनन्तरं तोर्लि ओके सो विद्युत् प्लस् लेखा तोर्लि इत्यनेन विद्युल् प्लस् लेखा धन्यवादः धन्यवादः मैथिली भगिनी आं भगिनी अस्मन् मनः
अत्र अस्मद् योगः मनः यरोनुनासिकेन नासिको वाति सूत्रेण अस्मन् मनः दकारस्य नकारः भवति अस्मन् मनः अस्मद् प्लस् मनः जष्ट्वं देन् अनुनासिकः रोनासिकेन नासिको वा इत्यनेन अस्मन् मनः अग्रिम श्रद्धावां लभते अत्र श्रद्धावान् योगः लभते तोर्लि इति सूत्रेण लकारे परे नकारस्य स्थाने अनुनासिकलकारः भवति अतः श्रद्धावान् लभते श्रद्धावान् लभते तोर्लि इत्यनेन नकारस्य अनुनासिकलकारस्य स्थाने अनुनासिकलकारः श्रद्धावान् प्लस् लभते भगिनी मतु प्रत्यय विषये सौम्या भगिनी उक्तवती मतु प्रत्यय अस्ति चेत् मकारस्य मत् वत् भवति अतः तत्र अनुनासि मकारः न भवति वकारः एव भवति मतु मत् मत् वत् भवति No, in some context, we have still makara. For example, Shaktiman, Kirtiman, wherever the... Vyanjanam asti chet, mat vat bhavati. Swarah asti chet eva, mat eva avashishyate. Ataha, Vyanjanam asti chet, mat vat makara bhavati. Makara ha, bhavati. But we don't know about Garutman. Regarding that, we are not sure about it. We'll find out. Astu. Dhanyavad. Raveena Bhagini. Agrima Masti. Shruyate va? वाग्मय जलां जशो अन्ते इति सूत्रेण वाग्मय वाङ्मय भवति प्रत्यये भाषायां नित्यम् इति वार्तिकेन नित्यम् अनुनासिकम् स्टार्टिङ्ग् इस् वाक् प्लस् मयम् वाग् प्लस् मयम् देन् अनुनासिक प्रत्यय भाषा नित्यम् इत्यनेन नित्यम् अनुनासिका भवति मयर् प्रत्यय सो वाङ् इति भवति नित्यम् अनुनासिका भवति वाङ् प्लस् मयम् अग्रिमं करु हसत् मुखं हसत् अगेन् जलां जशो अन्ति इति सूत्रेण हसद् मुखम् अनन्तरं यरो अनुनासिके अनुनासिको वा इति सूत्रेण वसन् मुखम् इति दकारस्य नकार विकल्पेन भवति अतः रूपद्वयं सिद्ध्यति हियर् इट् इस् ओन्ली दे आस्किङ्ग् द हसन् मुखं वी हव् टु स्प्लिट् इट् सो हियर् देयर् इस् नो नीड् टु मेन्शन् द ओके अस्तु हसत् प्लस् मुखं जलां दशोन्ते हसद् प्लस् मुखं मम प्रश्नम् अस्ति किन्तु अन्ते पृच्छामि अहम् ओके विपत् चित् चिनोति विपत् चिनोति विपदः अस्ति अहं न जानामि अत्र द नास्ति विपश्चित् प्लस् चिनोति स्टार्टिङ्ग् विपश्चित् चिनोति विपत् प्लस् चित् प्लस् चिनोति विपश्चित् टेक् इट् अस् विपश्चित् as one word and chinoti as one word okay
So vipat chinoti. The first that jalam jashanti iti sutrena. Chid chid anantaram kharicha. Yeah, okay. Chunaschuhu iti jakar bhavati tadantaram kharicha kharicha cha again bhavati punah cha bhavati to chinoti anantaram prathamam yat sankhi asti aham na janami shabda pad vipat asti va vipadah asti Are you asking about vipashchit, how that, the sandhi in that? Yeah, I don't know the real word. Apat, apat asti chet da bhavati, tadantaram, the same sandhi asti atrapi? Vipashchit, yeah, maybe vipas, I think vipas plus chit, then strutvam, vipa, the sakara becomes shakara, that's a possibility. If I'm putting it here, vipadaha, then sabhavati, visarjaniyasya saha iti sutrena, tadantaram shabhavati. No, vipas, that I'm not sure, but vipas plus chit, suppose we take vipas chit, vipas and chit, then so shuna ashtuhu ityanena sakarasya shakaraha bhavati vipaschit iti bhavati aham bhavati screen madhye darshayiti tada screen shot aham na completely na understanding agachyati So we have here we just say vipaschit plus chinoti. Okay. So then jalam dashonte vipaschid plus chinoti, then shrutvam vipaschid jataraha plus chinoti, then kharita vipaschit plus chinoti. That's enough. Any sandhi nasti atra vipaschit. It is there, yeah, could take it. If we have to do vipas plus chit, I think. Then the source to ask who it can be, vipas chit iti bhavati. Yadi visarga hasti chet sandhi samyak bhavati, anantar anyathana. Visarga ha. Vipaha chit. Then vipaha visargasya sa bhavati and anantaram sa sha bhavati stuna. No, the starting is only sakara. The starting is sakara only. The sakara becomes the, I'm not sure about the visarjanesa saha sutra number, I'm not sure. But the starting is only sakara. Vipas, it's a starting. Then toshtunashtuhu ityanena shrutvam bhavati. So no need to worry about vipaschit. Okay. Okay. Dhanyavad bhagini. Ramanathan Mahodaya, R. Ramanathan. Chin matram, chit plus matram. So, yaro anunasike anunasike sutre na, takara shastane, akara adesa bhavati. So, chit plus matram. Jashtvam bhavati, anantaram matram, matra is matras pratyaya. So, pratyaya bhasha nityam iti. Pratyaya bhasha nityam. Compulsory, no option here. So chit plus matram jashtva bhavati anantaram pratyaye bhashayam nityam ityanena dukarasya nityam anunasika bhavati chin plus matram kaschin mam kaschit plus mam
यरोनुनासिके अनुनासिक सूत्रेण कश्चित् प्लस् माम् जस्त्वं भवति कश्चित् बिकम्स् कश्चित् प्लस् माम् देन् कश्चित् बिकम्स् दकारस्य स्थाने नकार आदेशः भवति यरोनुनासिक अनुनासिक जस्त्वम् अनन्तरम् अनुनासिकः कश्चित् प्लस् मामस्य प्रारम्भरूपं जस्त्वं देन् अनुनासिकः कश्चिन् प्लस् माम् धन्यवादः क्वश्चन् प्रश्नः अस्ति अखिल भगिनी तत्र षष् योगः सरितः तत्र आसीत् खलु ष्टुनाष्टुः इत्यत्र तस्मिन् विषये एकः प्रश्नः अस्ति भगिनि तस्मात् पूर्वं मतुप्रत्ययस्य विषये एकः सूत्रः एकं सूत्रम् अस्ति भगिनि तत्र मादुपादायाश्च मतोर्वो यवादिभ्यः इत्यनेन सूत्रेण यवादिगणस्य शब्दानां विषये अस्य सूत्रस्य यरोनुनासिकेनु वा नासिको वा इत्य सूत्रस्य प्रसक्तिः न भवति तस्मात् कारणात् ककुद्मान् गरुत्मान् इत्येव भवति तत्र अस्मिन् विषये भगिनि तत्र खरीच इति मध्ये न पदान्तोरणाम् इति भवति खलु तत्र षड् योगः सरितः भवति परन्तु न पदान्तोरणाम् इत्यनेन ष्टुनाष्टु इत्यस्य प्रसक्तिः न भवति तस्मात् कारणात् खरीच खलु आमां अस्तु तदेव मम प्रश्नः आसीत् भगिनि धन्यवादः दट् वन् स्टेप् ऐ मीन् तत् विधिसूत्रं नास्ति परन्तु कुड् मेन्शन् दट् सो हियर् भगिनी क्वशन् इस् वि डोण्ट् देर् इस् प्राप्ति आफ् ष्टुत्वम् ओके सकार इस् देर् सकारस्तु ष्टुना ष्टुः प्राप्ति आफ् ष्टुत्वम् इस् देर् बट् न पदान्तोरणां दियर् दट् अकार इस् पदान्त सो न पदान्तोरणाम् इत्यनेन ष्टुत्वस्य निषेधः भवति सो वि डैरेक्ट्लि जष्टुं वि डैरेक्ट्लि डू द खरीच चर्तुम् अण्ड् वि गेट् षट् सरितः धन्यवादः भगिनि तावदेव So regarding that Matu Bhagini was saying, I will tell Soumya Bhagini, she will be explaining it, I mean, what's the reason for the regarding the Matu, she'll be explaining the next class. So, I'm not sure about that. Ishth plus Tatra Katham Stutva Nishedaha, the same thing, it is Takara. The takara is in the padanta. So, na padanta toranam ityanena nishedha bhavati. This padanta, the answer is the padanta, so it is nishedha.
Can you speak kaschit? Yes. Kas and chit. Kas iti eva prarambha bhavati. Chit iti bhavati. So shunashtuhu ityanena kaschit iti bhavati. You can split that. It iti padam va, yes, it actually it is an agama, idagama, just said like that, but it is a padam only. The word it, it is a padam. Nishash plus Nagaryaha. Should we get two forms at the end? Ah, yes, yes. Shash plus Nagar Yaha. Here, Shan Nagar Yaha. We also get Shad Nagar Yaha. Okay, because Yaro Nasika and Nasikova, it is Vikalpa. So we also get Shad Nagar Yaha. Okay, yes. Any other questions? She will wind up. Enakshara Samamnaya Mahigamya Maheshwarat Krishnam Vyakaranam Proktam Tasme Paninaye Namaham Vakyakaram Vararuchim Bhashya Patanjalim Paninim Sutra Karancha Pranatosmi Munitrayam Tatva Saraswatim Devim Shuddham Gunyam Karom Yaham Paniniya Praveshaya Laghu Siddhanta Komudim. Dhanyavadaha. So there's a question. Mitoshi, this Harisha not apply at the end. In Toshi, even Kharicha place, the form is the same. There is no the change happened. So Tosh, they actually Tosh plus She. Then Tunashtuhu Itanena, Tosh and She happens. So even if we apply Kharicha, the Shakara only again comes. So there is no, doesn't make any difference. So there is no need to apply. Okay. Dhanyavadaha.